नमो भगवते वासुदेवाय। अथ चतुर्थोऽध्यायः। श्रीशुक उवाच। कालस्ते परमाण्वादे द्विपरार्धावधिर्नृप। कथितो युगमानं च शृणु कल्पोऽलयावपि। चतुर्युगसहस्रं च ब्रह्मणो दिनमुच्यते। स कल्पो यत्र मनवश्चतुर्दश विशाम्पते। तदन्ते प्रलयस्तावान् ब्राह्मी रात्रिरुदाहृता। त्रयो लोका इमे तत्र कल्पन्ते प्रलयाय हि। एष नैमित्तिकः प्रोक्तः प्रलयो यत्र विश्वसृक्। शेतेनन्तासनो विश्वमात्मसात्कृत्य चात्मभूः। द्विपरार्धे त्वतिक्रान्ते ब्रह्मणः परमेष्ठिनः। तदा प्रकृतयः सप्त कल्पन्ते प्रलयाय वै। एष प्राकृतिको राजन् प्रलयो यत्र लीयते। आण्डकोशस्तु संघातो विघात उपसादिते। पर्जन्यः शतवर्षाणि भूमौ राजन्न वर्षति। तदा निरन्ये ह्यन्योन्यं भक्षमाणाः क्षुधार्दिताः। क्षयं यास्यन्ति शनकैः कालेनोपद्रुताः प्रजाः। सामुद्रं दैहिकं भौमं रसं सांवर्तको रविः। रश्मिभिः पिबते घोरैः सर्वं नैव विमुञ्चति। ततः संवर्तको वह्ने संकर्षणमुखोत्थितः। दहत्यनिलवेगोत्थः शून्यान् भूविवरानथ। उपर्यधः समन्ताच्च शिखाभिर्वह्नि सूर्ययोः। दह्यमानं विभात्यण्डं दग्ध गोमयपिण्डवत्। ततः प्रचण्ड पवनो वर्षाणामधिकं शतं। परः सांवर्तिको वाति धूम्रं खं रजसावृतं। ततो मेघकुलान्यङ्ग चित्रवर्णान्यनेकशः। शतं वर्षाणि वर्षन्ति नदन्ति रविसस्वनैः। तत् एकोदकं विश्वं ब्रह्माण्डविवरान्तरम्। तदा भूमिर्गन्धगुडं ग्रसन्त्याप उदप्लवे। ग्रस्तगन्धा तु पृथिवी प्रलयत्वाय कल्पते। अपां रसमथो तेजस्तालीयन्तेऽथ नीरसाः। ग्रस्ते तेजसो रूपं वायुस्तद्रहितं तदा। लीयते चानिले तेजो वायोः खं ग्रसते गुडम्। स वै विशति खं राजन् ततश्च नभसो गुडम्। शब्दं ग्रसति भूतादिर्नभस्तमनुलीयते। तैजसश्चेन्द्रियाण्यङ्ग देवान् वैकारिको गुणैः। महान् ग्रसत्यहङ्कारं गुणाः सत्त्वादयश्च तं। ग्रसते व्याकृतं राजन् गुणान् कालेन चोदितम्। न तस्य कालावयवैः परिणामादयो गुणाः। अनाद्यनन्तमव्यक्तं नित्यं कारणमव्ययम्। न यत्र वाचो न मनो न सत्त्वं तमो रजो वा महिदादयो मे। न प्राणबुद्धीन्द्रियदेवता वा न सन्निवेशः खलु लोककल्पः। न स्वप्नजाग्रन्न च तत्सुसुप्तम्। न खं जलं भूरनिलोऽग्निरर्कः। संसुप्तवच्छून्यवदप्रतर्क्यं तन्मूलभूतं पदमामनन्ति। लयः प्राकृतिको ह्येष पुरुषा व्यक्तयोर्यदा। शक्तयः सम्प्रलीयन्ते विवशाः कालविद्रुताः। बुद्धीन्द्रियार्थरूपेण ज्ञानं भाति तदाश्रयम्। दृश्यत्वाभ्यतिरेकाभ्यामाद्यन्तवद्वस्तु यत्। दीपश्चक्षुश्च रूपं च ज्योतिषो न पृथक् भवेत्। एवं धीः खानि मात्राश्च न स्युरन्यथमादृतात्। बुद्धिर्जागरणं स्वप्नः सुसुप्तिरिति चोच्यते।
मायामात्रमिदं राजन् नानात्वं प्रत्यगात्मनि यथा जलधरा व्योम्नि भवन्ति न भवन्ति च ब्रह्मणीदं तथा विश्वम् अव्यव्योदयाप्ययात् सत्यं ह्यवयवः प्रोक्तः सर्वावयविनामिह विनार्थेन प्रतीयेरन् पटस्येवाङ्गतन्तवः यत्सामान्यविशेषाभ्यामुपलभ्येत स भ्रमः अन्योन्यापाश्रयात् सर्वमाद्यन्तवद्वस्तु यत् विकारः ख्यायमानोऽपि प्रत्यगात्मानमन्तरा न निरूप्योऽस्त्यणुरपि स्याच्चेच्चित्सम आत्मवत् न हि सत्यस्य नानात्वम् अविद्वान् यदि मन्यते नानात्वं छिद्रयोर्यद्वद् ज्योतिषोर्वातयोरिव यथा हिरण्यं बहुधा समीयते नभिक्रियाभिर्व्यवहारवर्त्मसो एवं वचोभिर्भगवान् दोक्षजो व्याख्यायते लौकिकवैदिकैर्जनैः यथा घनोर्कप्रभुर्गदर्शितो ह्यर्कांशभूतस्य च चक्षुषस्तमः एवं त्वहं ब्रह्मगुणस्तदीक्षितो ब्रह्मांशकस्यात्मन आत्मबन्धनः घनो यदार्कप्रभवो विदीर्यते चक्षुः स्वरूपं रविमीक्षते तदा यदा ह्यहङ्कार उपाधिरात्मनो जिज्ञासया नश्यति तर्ह्यनुस्मरेत् यदैवमेतेन विवेकहेतिना मायामयाहङ्करणात्मबन्धनं चित्वाच्युतात्मानुभवोऽवतिष्ठते तमाहुरात्यन्तिकमङ्गसम्प्लवम् नित्यदा सर्वे भूतानां ब्रह्मादीनां परं तप उत्पत्तिप्रलयावेके सूक्ष्मज्ञाः सम्प्रचक्षते कालस्रोतो जवेनासु ह्रियमाणस्य नित्यदा परिणामिनामवस्थास्था जन्मप्रलय हेतवः अनाद्यन्तवतानेन कालेनेश्वरमूर्तिना अवस्थानैव दृश्यन्ते वियति ज्योतिषामिव नित्यो नैमित्तिकश्चैव तथा प्राकृतिको लयः आत्यन्तिकश्च कथितः कालस्य गतिरीदृशी एताः कुरुश्रेष्ठ जगद्विधातुर्नारायणस्याखिलसत्त्वधाम्नः लीलाकथास्ते कथिताः समासतः कास्नेन नाजोऽप्यभिधातुमेषः संसारसिन्धुमतिदुस्तरमुत्थितेषोर्नान्यप्लवो भगवतः पुरुषोत्तमस्य लीलाकथारसनिसेवडमन्तरेण पुंसो भवेद्विविधदुःखदवार्धितस्य पुराणसंहितामेतां ऋषिर्नारायणोऽव्ययः नारदाय पुरा प्राह कृष्णद्वैपायनाय सः स वै मह्यं महाराज भगवान् बादरायणः इमां भागवतीं प्रीतः संहितां वेदसंहिताम् एतां वक्षत्यसौ सूत ऋषिभ्यो नैमिषालये दीर्घसत्त्विकुरुश्रेष्ठ सम्प्रष्टः सौनिकादिभिः। जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां 12 स्कन्धे चतुर्थोऽध्यायः। श्रीकृष्णार्पणमस्तु।